ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ ಛಾಯಾಪುತ್ರ ಶನಿದೇವರು ಒಳ್ಳೆಯವರಿಗೆ ಒಳ್ಳೆಯವರು ಮತ್ತು ಕೆಟ್ಟವರಿಗೆ ಕೆಟ್ಟವರು ನಾವು ಒಳ್ಳೆಯವರಾಗಿದ್ದರೆ ಶನಿದೇವರು ನಮಗೆ ಒಳ್ಳೆಯದನ್ನೇ ಮಾಡ್ತಾರೆ ಇವತ್ತು ನಾವು ಕೇಳ್ತಿರುವುದು ಛಾಯಾಪುತ್ರ ಶನಿದೇವರ ಅತ್ಯಂತ ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರ ಈ ಮಂತ್ರ ನಮಗೆ ಶುಭ ಪ್ರಸಾದವನ್ನು ಕೊಡ್ತದೆ ಅಂದರೆ ಶುಭ ಫಲವನ್ನೇ ಕೊಡ್ತದೆ ಶನಿದೇವರ ಆಶ್ರಯ ತಗೊಂಡು ನಾವು ಈ ಮಂತ್ರವನ್ನು ಕೇಳಿದ್ರೆ ನಮ್ಮ ಪ್ರಾರ್ಥನೆಗಳು ತುಂಬಾ ಬೇಗ ಈಡೇರ್ತವೆ ಮತ್ತು ನಮ್ಮ ಮನೋಭೀಷ್ಟಗಳು ಅತಿ ಶೀಘ್ರದಲ್ಲಿ ಈಡೇರ್ತವೆ ಮುಖ್ಯವಾಗಿ ಈ ಮಂತ್ರ ನಾವು ತಿಳಿದು ಅಥವಾ ತಿಳಿಯದೆ ಮಾಡಿದ ತಪ್ಪಿಗೆ ಕ್ಷಮೆಯನ್ನು ಕೊಡ್ತದೆ ಮತ್ತು ಸದಾ ಶುಭ ಫಲಗಳನ್ನೇ ಕೊಡ್ತದೆ ಬೇಸಿಗೆ ಕಾಲದಲ್ಲಿ ಒಂದು ಪ್ರಾಕೃತಿಕ ಎಸಿಯ ಬಗ್ಗೆ ಇವತ್ತು ನಾನು ಹೇಳ್ತೇನೆ ಈ ಎಸಿ ಮಾಡಲಿಕ್ಕೆ ಯಾವುದೇ ಖರ್ಚು ಆಗುವುದಿಲ್ಲ ಈ ಎಸಿ ತಯಾರಿಸ್ಲಿಕ್ಕೆ ನಿಮ್ಮ ಬಳಿ ವೇಸ್ಟ್ ಬಟ್ಟೆಗಳು ಇದ್ರೆ ಸಾಕು ಏನು ಮಾಡಬೇಕಂದ್ರೆ ವೇಸ್ಟ್ ಬಟ್ಟೆಗಳನ್ನು ಅಥವಾ ಒಗೆದ ಬಟ್ಟೆಗಳನ್ನು ನೀರಿನಲ್ಲಿ ಹಾಕಿ ಹಿಂಡಿ ಈ ಒದ್ದೆ ಬಟ್ಟೆಯನ್ನು ನೀವು ವಾಸಿಸುವ ರೂಮ್ ಅಲ್ಲಿ ಒಣಗಿಸಲಿಕ್ಕೆ ಹಾಕಿ ನಂತರ ಫ್ಯಾನ್ ಅನ್ನು ಆನ್ ಮಾಡಿ ಆಗ ರೂಮ್ ತುಂಬಾ ಗಾಳಿ ಬರ್ತದೆ ಹೀಗೆ ನಿಮ್ಮ ಪ್ರಾಕೃತಿಕ ಎಸಿ ತಯಾರಾಗ್ತದೆ ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ ತಾಯಿಯ ವಾಸಸ್ಥಾನ ಯಾವುದು ಅಂತ ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಡಿ ಶ್ರೀಹರಿದೇವರ ವಕ್ಷಸ್ಥಳ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಶಾಂತಲಾ ಶಾಂತಲಾ ಅವರೇ ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಬಿಡಬೇಡಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ ಛಾಯಾಪುತ್ರ ಶನಿದೇವರ ಬಣ್ಣ ಯಾವುದು ಎ ಕೆಂಪು ಬಿ ಕಪ್ಪು ಸಿ ನೀಲಾಂಜನ ಸಮಾಭಾಸ ಡಿ ಬಿಳಿ ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಛಾಯಾಪುತ್ರ ಮಂತ್ರವನ್ನು ನೂರ ಎಂಟು ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಛಾಯಾಪುತ್ರಾಯ ನಮಃ ಅಂತ ಕಮೆಂಟ್ ಮಾಡಿ ಚಾನಲಿಗೆ ಹೊಸೊಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ ಆಲ್ ಅನ್ನೋ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ ಪ್ರಸಾದಂ ಕುರು ಮೇ ಸೌರೇ ವರಾರ್ಧೇಹಂ ತವಾಶ್ರಿ ಸೌರೆ ಕ್ಷಮಸ್ವಾಪರಾಧಂ ಸರ್ವಭೂತಹಿ ಚ प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षम सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षमस्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवा श्रितः सौरे क्षमस्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवा श्रितः सौरे क्षमस्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षम स्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षमस्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षम स्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षमस्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षम सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षमस्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षम सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षमस्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षम सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षमस्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षम सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षमस्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षमस्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षमस्वापराधं सर्वभूतहिताय mm. च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षमस्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षमस्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षम सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षमस्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षम सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षमस्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षम सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षमस्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षमस्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षमस्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षम सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षमस्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षम सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षमस्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षम सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षमस्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षम सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षमस्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षम सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षमस्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षम सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षम सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षम सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षमस्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षम सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षमस्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षम स्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षमस्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षम सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षमस्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षम सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षमस्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षम सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षमस्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षम सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षम सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षम सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षमस्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षम सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षमस्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षम सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षमस्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षम सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षमस्वापराढं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षम स्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षमस्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षम स्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षमस्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षम सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षमस्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षम स्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षमस्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षम सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षमस्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षम स्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षमस्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षम स्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षमस्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षम स्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षमस्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षम स्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षमस्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षम सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षमस्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षम स्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षमस्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षम स्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षम स्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षम स्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षमस्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षम सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षमस्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षम सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षमस्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षम स्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षमस्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षम स्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षमस्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षम स्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षमस्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षम सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षमस्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षम स्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षमस्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षम सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षमस्वापराधं सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षम सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षम सर्वभूतहिताय च प्रसादं कुरु मे सौरे वरार्धेऽहं तवाश्रितः श्रितः सौरे क्षमस्वापराधं सर्वभूतहिताय च